श्री गणेश स्तोत्र श्री गणेशाय नमः। गणानामधीपश्चण्डो गजवक्त्रस्त्रिलोचनः प्रसन्नो भवतान्नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः। लम्बोदरश्च विकटो विघ्नराजो गणाधिपः। धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य महात्मनः। यः पठेत् श्रूयाद्वापि सर्वविघ्नहराणि वै। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। मुख्य द्वादश नामानि गणेशस्य समाहितः। यः पठेत् तु शिवोक्तानि स लभेत् सिद्धमुत्तमाम्। प्रथमं वक्रतुण्डं तु चैकदन्तं द्वितीयकम्। तृतीयं कृष्णपिङ्गं तु चतुर्थं तु कपर्दिनम्। लम्बोदरं पञ्चमं तु षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम्। नवमं बालचन्द्रं तु दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं मन्त्रनायकम्। पठते शृणुते यस्तु गणेशस्तवमुत्तमम्। विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमम्। भार्यार्थी लभते भार्या मोक्षार्थी परमं पदम्।